वेल्कम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः हार्दं स्वागतं व्याहरामः। मम नाम जयरामकृष्णः इति तिरुपतिस्थराष्ट्रीयसंस्कृतविद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। सम्प्रति नागेशोपाध्यायप्रणीतवैयाकरणसिद्धान्तलघुमञ्जूषां समाश्रित्य यत् पंचदशं पत्रं वर्तते पाठ्यक्रमे, तत्र कर्तृकर्मणोः कृति इति सूत्रार्थविचारः। नाम एतत् सूत्रसम्बद्धतया द्वितीयः अयं पाठः आरभ्यते। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा प्रस्तावना, उपोद्घातः, पाणिनीयसूत्राणां लाक्षणिकानुशासनत्वनिराकरणं, तिङ्योगे द्वितीयान्तेन कृद्योगे षष्ठ्यन्तेन च कर्मणः आकाङ्क्षा, कृतपूर्वी इति शब्दस्य साधुत्वप्रदर्शनं, भाष्यप्रामाण्येन सूत्रे अस्मिन् कृद्ग्रहणप्रयोजनविचारः, अन्ते पाठस्य सारः इत्येते अंशाः अस्मिन् पाठे मुख्याः भवन्ति। अतीते पाठे कर्तृकर्मणोः कृति इति सूत्रस्य लघुव्याख्यानं कृतं। तत्र कृति इति पदस्य अनावश्यकता पूर्वपक्षिणा दार्ढ्येन शङ्किता। अत्र यद्यपि केचन प्रश्नाः विहिताः। कथम् इत्युक्ते नलोकाव्यय निष्ठा खलर्थतृणाम् इति सूत्रे अनुवृत्त्यर्थं प्रकृतसूत्रे कृद्ग्रहणम् आवश्यकं किल इति। न, तत्र अनुवृत्तेः आवश्यकतां विनापि अभीष्टः अर्थः सिद्ध्यति इत्युक्तं पूर्वपक्षिणा। भवतु उभयप्राप्तौ कर्मणि इति अग्रिमे सूत्रे उभयप्राप्तौ इत्यत्र बहुव्रीहि सूचनाय अर्थात् अन्यपदार्थबोधक पदग्रहणाय अस्मिन् सूत्रे कृति इति पदं कृतम् इति चेत् तत्र अन्यपदार्थबोधनार्थमपि कृति इति पदम् अनावश्यकम् इत्युक्तं। तदनन्तरं प्रश्नः कृतः, भोः कृति इति यत् पदं प्रत्ययपरं नास्ति, किन्तु करोति इति कृत् इति व्युत्पत्त्या कृत् नाम कर्ता इत्यर्थः। इदं सूत्रं किं करोति इत्युक्ते कर्तृकर्मणोः कृति इति सूत्रे कृत् नाम कर्ता। कर्ता नाम कीदृशः इत्युक्ते प्रधानः कर्ता वा भवतु अप्रधानः कर्ता वा भवतु उभयत्रापि षष्ठीसिद्ध्यर्थं कृद्ग्रहणं कृतम्। एवञ्च कृद्ग्रहणं कर्तृवाचकम् इत्येवं रीत्या तदर्थबोधनार्थम् आवश्यकम् इति चेत् तत्र तदर्थमपि नावश्यकमेव इति। अनया रीत्या सर्वैरपि प्रकारैः अस्मिन् सूत्रे कृद्ग्रहणम् अनावश्यकम् इति पूर्वपक्षिणा महान् आक्षेपः प्रदर्शितः। सम्प्रति एतत् पाठसम्बद्धतया उपोद्घातरूपेण केचन अंशाः उच्यन्ते। कर्तृकर्मणोः कृति इति लाक्षणिकानुशासनम् इति वदन्ति नैयायिकाः मीमांसकाश्च। तन्मतं निराकृत्य इदं सूत्रं शक्तिग्राहकमेव इति प्रतिपादयिष्यते। एवं कृति अस्मिन् सूत्रे कृति इति पदं सप्तम्यन्तं, कीदृशसप्तम्यन्तम् इत्युक्ते कारकसप्तम्यन्तं नास्ति, किन्तु उपपदसप्तम्यन्तं, यस्य च भावेन भावलक्षणसूत्रानुसारेण अत्र कृति इति सत्सप्तम्यन्तम् इति विषयः निरूपयिष्यते। कृतपूर्वी इति शब्दः न साधुः इति केनचित् शङ्का कृता। तत् शङ्का निराकरणपूर्वकं तस्य शब्दस्य साधुत्वं प्रदर्श्यते। ततः महाभाष्यरीत्या कृतपूर्वी इत्यत्र समन्वयः क्रियते। अन्ते पाठस्य सारः इत्येवमाद्याः अंशाः अत्र निरूपयिष्यन्ते। सम्प्रति कृष्णस्य कृतिः
इत्यत्र कर्ता, जगतः कर्ता इत्यत्र कर्म षष्ठ्यर्थः। कर्तृकर्मणोः कृति इति सूत्रात् यत्तु अनयोः लक्षणाबोधकं सूत्रम् इति तन्न शक्तिग्राहकत्वस्यैव औचित्यात् लाक्षणिकार्थानुशासनस्य क्वापि अभावात् गंगायां घोषः इत्यादौ आरोपिताधारत्वादिमतोऽपि अधिकरणसंज्ञा इति तत्र सप्तम्याः शक्तिरेव आधारोऽधिकरणमित्यादौ आरोपिताधारादेरपि ग्रहणम् अन्यत्र उक्तम् इति नागेशोपाध्यायस्य पंक्तयः। सम्प्रति आसां पंक्तीनाम् अर्थः विव्रियते। अस्मिन् सूत्रे कृति इति सत्सप्तम्यन्तम् इत्युक्तम्। अत्र किं मानं नाम अधिकरणसप्तमी कुतः भवितुं नार्हति इति चेत् स्नान्नलोपः इति सूत्रसम्बद्धः यः कैयटग्रन्थः तद्व्याख्यानभूतः यः उद्योतग्रन्थः तयोः उभयोः दर्शनेन कुत्र स्नानलोप इति सूत्रभाष्यसम्बद्धकैयटग्रन्थेन एवम् उद्योतग्रन्थेन च अस्मिन् सूत्रे कृति इति पदं सत्सप्तम्यन्तम् इति स्पष्टं ज्ञायते। अत्र नाम स्नानलोप इति सूत्रे कैयटः एवं रीत्या वदति। कथं पुनः संभवत्यां परसप्तम्यां सत्सप्तमी शक्या विज्ञातुम् यथेष्टं वाक्यशेषाध्याहाराददोषः किङिति सत्येव इति विज्ञायमाने पौर्वापर्य अनाश्रयणात् तस्मिन् इति परिभाषायाः उपस्थानं नास्ति इति तत्र प्रसंगात् किङिति च इति सूत्रस्य प्रस्तावना आगता। तदानीं तत्र इदमुक्तम्। अत्र एतावता कैयटग्रन्थः एवमस्ति। कथं पुनः संभवत्यां परसप्तम्यां सत्सप्तमी शक्या विज्ञातुम् किङिति च इत्यत्र समाधानमुक्तं यथेष्टं वाक्यशेषाध्याहारात् अदोषः किङिति सत्येव इति विज्ञायमाने पौर्वापर्य अनाश्रयणात् तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषे उपस्थानं नास्ति। एतावत् किं जातं तत्र किङिति च इत्यत्र या सप्तमी सत्सप्तमी इति कैयटेन तत्र निरूपितम्। अत्र उद्योतकारः नागेशोपाध्यायः उपपदविभक्तेः कारकविभक्तिर्बलीयसी इति न्यायेन अधिकरणसप्तम्येव तत्र उचिता। अत एव कर्तृकर्मणोः कृति इति सूत्रे नैतस्याः प्रवृत्तिः एतस्याः न प्रवृत्तिः। एतस्याः नाम कोऽर्थः तस्मिन् निर्दिष्टे पूर्वस्य इत्येतस्याः परिभाषायाः न प्रवृत्तिः कृति इति सत्सप्तमीत्वात्। अनन्तरं तत्र उक्तं कृति सति इत्युक्तं सत्सप्तम्यन्त प्रदर्शनार्थं प्रत्यासत्या तत्प्रकृत्यर्थकर्तृकर्मणोः षष्ठी इति तदर्थः नाम कर्तृकर्मणोः कृति सूत्रस्य अर्थः इति। सम्प्रति एतावता किं सम्पन्नमित्युक्ते स्नान्यलोपः इति सूत्रसम्बद्धस्य कैयटग्रन्थस्य उद्योतग्रन्थस्य च विलोकनेन अस्मिन् सूत्रे कर्तृकर्मणोः कृति इति सूत्रे कृति इति पदं सत्सप्तम्यन्तं न तु अत्र अधिकरणसप्तमी इति ज्ञायते। एवं स्थिते कर्तृकर्मणोः कृति इति सूत्रं लाक्षणिकानुशासनम् इति वदन्ति नैयायिकाः मीमांसकाश्च। तदत्र निराक्रियते। यत्र शक्यतावच्छेदक ऐक्यसंभवः
తత్సూత్రం శక్తిగ్రాహకం. సంప్రతి తేషాం మతం నిరూప్యతే, నైయాయికానాం మీమాంసకానాం చ మతం నిరూప్యతే. యత్ర శక్యతావచ్ఛేదక ఐక్య సంభవః తత్సూత్రం శక్తిగ్రాహకం. యత్ర తో శక్యతావచ్ఛేదక ఐక్య సంభవో నాస్తి తత్సూత్రం లాక్షణికానుశాసనం. అకథితంచ ఇత్యాదీనాం లాక్షణికానుశాసనత్వం ఉక్తం. ఇదం లాక్షణికానుశాసనం నతు శక్తిగ్రాహకం. ఏతావత అకథితంచ నామ తన్మతే కర్తురీప్సితతమం కర్మ ఇత్యేవ శక్త్యా తత్ర అర్థబోధకం భవతి. అకథితంచ ఇత్యాదీని కర్మసంజ్ఞా విధాయకాని యాని తాని సర్వాణ్యపి లాక్షణికానుశాసనాన్యేవ. తద్వత్ కర్తృకర్మణో కృతే ఇది సూత్రోపి లాక్షణికానుశాసనం నతు శక్తిగ్రాహకం ఇది తే వదంతి. తత్ర ప్రశ్నః క్రియతే, భోః విభక్తౌ నలక్షణా ఇతి నియమః అస్తి కిల, తదనుసారేణ విభక్తి విషయే లక్షణా న స్వీకర్తవ్యా ఇతి. ప్రకృతే కర్తృకర్మణో కృతే ఇది సూత్రేణ షష్ఠీ విభక్తిర్విధీయతే. అతః అత్ర లక్షణయా అర్థబోధः కథం వా యుజ్యతే ఇది శంక ఆయాతి. తైః సమాధానముచ్యతే, విభక్తౌ నలక్షణా ఇతి జరన్నైయాయికాः వదంతి. తత్ర అయం నియమः అస్తి నాస్తి శంక. కింటు తస్య నియమస్య కః అర్థः ఇత్యుక్తే యస్మిన్ అర్థే ప్రత్యయాः శాస్త్రేణ అనుశిష్టాः తస్మిన్ అర్థే తే ఏవ ప్రత్యయాः సాధవः నతు అన్యే. నియమస్య అర్థः పునః జాగృతే శ్రూయతాం. యస్మిన్ అర్థే ఏ ప్రత్యయాः శాస్త్రేణ అనుశిష్టాः తస్మిన్ అర్థే తే ఏవ ప్రత్యయాः సాధవः నతు అన్యే ఇతి. యథా కర్మణి ద్వితీయా ఇది సూత్రం. తస్మిన్ అర్థే లక్షణయాపి తృతీయా న సాధ్వి. భగవతా పాణినినా కిముక్తం కర్మణి ద్వితీయా నామ కర్మణ్యవేవ అర్థే ద్వితీయా భక్తిర్భవతి అథవా కర్మణి ద్వితీయా విభక్తిరేవ భవతి ఇత్యుక్తే తస్మిన్ అర్థే నామ కర్మణి అర్థే ద్వితీయా విభక్తిరేవ కర్తవ్యా భవతి. తత్ర లక్షణయా తృతీయా భక్తి ప్రవర్తతే నామ క్వచిత్ తృతీయా భక్తి ప్రయుజ్యతే. తృతీయా భక్తేః అర్థः కः? లక్షణయా అత్ర కర్మార్థः इति तु न वक्तव्यम् इत्येव अर्थः विभक्तौ न लक्षणा इति नियमस्य. यदि अन्यविभक्त्यर्थे विभक्त्यन्तरविधायकं जागर्ति तत्र लक्षण. जाग्रते पश्यन्तु. अन्यविभक्त्यर्थे विभक्त्यन्तरविधायकं जागर्ति तत्र लक्षण. यथा प्रकृते नाम कर्तृकर्मणो कृति सूत्रविषये आलोचयामः. कर्तृर्थे कर्तृकरणयोस्तृतीया इति सूत्रेण तृतीया विभक्ति अनुशिष्टा. एवं कर्मणि कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्ति अनुशिष्टा. एवं स्थिते तस्मिन् एव अर्थे नाम कर्तृर्थे कर्मार्थे च प्रकृतसूत्रेण अर्थात कर्तृकर्मणो कृति सूत्रेण षष्ठी विभक्तिर्विधीयते. अतः लक्षण अत्र निराबाधैव. अवश्यं लक्षण वक्तुं शक्यते एव. सम्प्रति तेषां मतं निरूप्यते. एषैव आनुशासनिकी लक्षणा इति व्यवह्रियते. नाम निरूढलक्षणा स्थले इदं प्रोक्तम्. अन्या काचन लक्षणा वर्तते यथा सांप्रतिकी लक्षणा इति. स्वर्गकामो यजेत इति वाक्यम्. अत्र स्वर्गकामः इति यः शब्दः अस्ति अयं शब्दः लक्षणया एकदेशं स्वर्गं बोधयति.
एवं कामः स्वर्गकामः इत्यत्र प्रथमाविभक्तिः वर्तते। प्रथमाविभक्तिः कर्मत्वं च लक्षयति। अस्याः लक्षणायाः किं नाम इत्युक्ते साम्प्रतिकी लक्षणा इति। तेन स्वर्गकामो यजेत इति वाक्यस्य मीमांसकानां मध्ये अर्थः भवति स्वर्गं यागेन भावयेत्। एतावता किं सम्पन्नम् इत्युक्ते कर्तृः कर्मणो कृति इति सूत्रं लाक्षणिकानुशासनमेव। आनुशासनिकी लक्षणै तत्र उच्यते इति तैः नाम नैयायिकैः मीमांसकैश्च तेषां मतं प्रदर्शितं। नागेशोपाध्यायः वदति नेदं लाक्षणिकानुशासनम्। आदौ कर्तृकर्मणो कृति इति सूत्रं लाक्षणिकानुशासनं नास्ति इति प्रतिपाद्यते। कथम् इत्युक्ते इदमपि सूत्रं शक्तिग्राहकमेव। कुतः? शक्तिग्रहं व्याकरणोपमानकोशाप्तवाक्याद् व्यवहारतश्च वाक्यस्य शेषाद् विवृतेर्वदन्ति सान्निध्यतः सिद्धपदस्य वृद्धाः इति वृद्धोक्ति। शक्तिग्रहः कथं भवति इत्युक्ते व्याकरणेन इति आद्यांशः एव सः आद्यांशः। तेन किं ज्ञायते? व्याकरणशास्त्रे यानि सूत्राणि सन्ति सर्वाण्यपि तानि शक्तिग्राहकाण्येव भवन्ति, न तु लाक्षणिकानुशासनानि। व्याकरणं शक्यार्थे एव पदम् अनुशास्ति, तत्र नास्ति शङ्का। लः कर्मणि च भावे च कर्मकेभ्यः इति सूत्रं यद्वर्तते कर्त्रादौ शक्तिग्राहकमेव तत्सूत्रम्। एवं स्थिते तत्र प्रसङ्गादुच्यते लः कर्मणि च भावे च कर्मकेभ्यः इति सूत्रे कर्तरिकृत् इत्यतः कर्तरि इति अपकृष्यते। शक्यतावच्छेदकलाघवात् कृतिरेव तिङर्थः इति। कर्तरि लक्षणा इति मीमांसकः। नाम यत्र तिङ् श्रूयते पचति गच्छति यजते इत्यादौ तिङर्थः कः इत्युक्ते शक्यतावच्छेदकलाघवात् कृतिः तिङर्थः। तर्हि कर्तुः भानं कथं भवति इत्युक्ते लक्षणया भवति इति ते वदन्ति। तेषां कृते इदं समाधानं तर्हि भवदुक्तरीत्या लाघवात् तिङां कृतिः अर्थः इत्युच्यते चेत् कृदन्तस्थलेपि पाचकः पक्त इत्यत्रापि कृदन्तस्थले कृत्प्रत्ययानामपि लाघवात् कृतिरेव वाच्या कर्ता तु लक्षणया लभ्यते इति वयं वदामश्चेत् सर्वशास्त्रविरोधिता। नाम भवतामपि शास्त्रं तत्र नाङ्गीकरोति। अतः अत्र लः कर्मणि च इत्यादीनि वा सूत्राणि यानि कानिचन सूत्राणि भवन्ति व्याकरणशास्त्रे सर्वाण्यपि सूत्राणि शक्तिग्राहकाण्येव भवन्ति, लाक्षणिकानुशासनानि इति नाम्ना कान्यपि सूत्राणि न सन्त्येव। तदुपरि शङ्का, भोः गङ्गायां घोषः इति प्रयोगः अस्ति। तत्र सप्तमी विभक्तिः श्रूयते। सप्तमी कस्मिन्नर्थे इत्युक्ते सप्तम्यधिकरणे चेत् सूत्रेण अधिकरणे अर्थे सप्तमी उक्ता। किन्तु गङ्गायाम् इत्यत्र अधिकरणत्वं नाम किम् औपश्लेषिको वा वैषयिको वा अभिव्यापको वा कोऽपि तत्र भवितुं नार्हति। किन्तु सप्तमीविभक्तिः श्रूयते। अतः अत्र लाक्षणिकः एव अर्थः स्वीकर्तव्यः इति। लक्ष्यार्थः स्वीकर्तव्यः सामीप्यरूप्यार्थः इति चेत् समाधानम् उच्यते, भोः गङ्गायाम् इत्यत्र या सप्तमीविभक्तिः श्रूयते आरोपितम् आधारत्वं तत्र वर्तते। आरोपिताधारेऽपि सप्तम्याः शक्तिरेव। इदं कथं भोः आरोपितेऽप्यर्थे शक्तिः कथम् इत्युक्ते साधकतमं करणम् इति सूत्रे वस्तुतः साधकं करणम् इत्येतावत् अलं। कुतः इत्युक्ते कारके इति सूत्रम् अधिक्रियते।
साधकं कारकम् इति द्वावपि शब्दौ पर्यायौ एतावत् कारके इत्यधिकारादेव साधकत्वरूपे अर्थे लब्धे सति पुनः साधकम् इति पदम् अतिशयेन साधकम् इत्यर्थं गमयत्येव तथा च तमग्रहणं व्यर्थमेव इति शङ्कायां सत्यं व्यर्थं सत् किं ज्ञापयति इत्युक्ते कारकाधिकारे गौणाधारस्यापि ग्रहणम् इति। अनया रीत्या गङ्गायां घोषः इत्यत्र या सप्तमविभक्तिः श्रूयते तत्र आरोपितम् आधारत्वं वर्तते इति हेतोः गौणाधारस्य तत्र ग्रहणं भवति। अनया रीत्या अत्र प्रसङ्गात् व्याकरणसूत्राणां लाक्षणिकानुशासनत्वं यत् प्रतिपादितं नैयायिकैः अथवा मीमांसकैः तत्तु सुस्पष्टं निराकृतं श्रीमता नागेशोपाध्यायेन। एवं स्थिते कृत्प्रकृत्यर्थे कस्य इत्येव कर्माकाङ्क्षा प्रदर्शनम् अनुशासनेन तत्र तस्याः एव साधुत्वम् अत एव पचन् इत्यादौ शत्रादि प्रकृत्यर्थे किम् इत्येव आकाङ्क्षा प्रदर्शनं षष्ठी निषेधात्। एतेन विजातीय आकाङ्क्षा प्रदर्शनात् तिङ् प्रकृत्यर्थ कर्मत्वात् कृत् प्रकृत्यर्थ कर्मत्वं विजातीयम् इत्यपास्तम्। अत्र आदौ स्थूलतः किञ्चित् वदामि। कृदन्तस्थले यथा पचन् इत्युक्ते किं पचन् इति किं शब्देन कर्मणः आकाङ्क्षा भवति। पचति इत्यत्र अपि एवमेव किं पचति इति। एवं स्थिते पाचकः इति वर्तते चेत् कस्य पाचकः अनया रीत्या किं जातं तिङन्तस्थले तु किम् इत्याकाङ्क्षा भवति शत्रन्तस्थलेपि किन्तु इतरत्र तृजाद्यन्तस्थले तु कस्य इत्याकाङ्क्षा भवति कर्मणः विषये। अतः केचन किं वदन्ति इत्युक्ते तत्र विद्यमानं कर्म अन्यत् कुत्र तिङन्ताकाङ्क्षायां विद्यमानं कर्म अन्यत् कृदन्ते विद्यमानं कर्म अन्यत् इदमुभयं विजातीयमेव इति ये वदन्ति तेषां कृते इदं समाधानं नागेशोपाध्यायेन दत्तं। कृत्प्रकृत्यर्थे नाम ओदनस्य पाचकः इत्यादौ कस्य इत्येव कर्माकाङ्क्षा। उदाहरणार्थं पाचकः इति वर्तते। किं पाचकः इति प्रश्नः नैव भवति। कस्य पाचकः इति कर्माकाङ्क्षा। तण्डुलं पचति इत्यादिषु स्थलेषु तु किम् इति तत्र आकाङ्क्षा। किं पचति किं शब्देन आकाङ्क्षा। प्रकृतसूत्रेण षष्ठी विधानात् कस्य इत्येव आकाङ्क्षा स्वरूपम्। अतएव पचन् इत्यत्रापि किमित्येव कुतः इत्युक्ते तत्रापि वस्तुतः कस्य इत्येव यतोहि पचन् इति कृदन्तं भवति किन्तु नलोकावि इत्यादिना सूत्रेण तत्र षष्ठी निषेधात् द्वितीया विभक्तिरे भवति इति हेतोः यथा तिङन्ते स्थले पचति इत्युक्ते किम् इति स्वरूपं तत्र भवति पचन् पचमानः इत्यत्रापि किमित्येव तत्र आकाङ्क्षा भवति। एवं स्थिते उभयत्रापि भिन्नं कर्मत्वम् इति ये वदन्ति तत् निरस्तम्। उभयत्रापि कर्म समानमेव अस्ति नात्र भिन्नं कर्म किन्तु तिङन्तस्थले एवं शत्राद्यन्तस्थले वा द्वितीया विभक्त्यन्तेन कर्मणः आकाङ्क्षा नुलाद्यन्तस्थले तु कर्तृकर्मणोसूत्रेण षष्ठी विधानात् कस्य इत्येव आकाङ्क्षा भवति। तावत् तत्र विद्यमानं कर्म अन्यद् भवति अत्र विद्यमानं कर्म अन्यद् भवति इति तु वक्तुं नैव शक्यते। कृतपूर्वी कटम् इत्यादौ कर्तृकर्मणोः कृते इति सूत्रेण षष्ठी तत्र कृति इत्येतत् सामर्थ्येन कृदन्तशक्तिज्ञानसहकारेण उपस्थितकृत्प्रकृत्यर्थक्रियायाः
कर्तृकर्मणोः षष्ठी इति तदर्थात् अन्यथा तिङ्योगे निषेधेन कृद्योगे एव षष्ठी सिद्धौ तद्वैयर्थ्यं स्पष्टमेव इत्यन्यत्र निरूपितं। प्रकृते च कृत इत्यत्र न कर्मणि क्तः द्वितीया अनापत्तेः किन्तु फलांशे आहार्याभाव आरोपमात्रेण अकर्मकत्वं स्वीकृत्य भावे कार्यः यद्वा कर्मविशेषस्य तत्तद्रूपेण प्रागन्वय अविवक्षया अकर्मकत्वात् भावे क्तः स च कृतपूर्वी अधीति इत्यादि वृत्तिविषये एव इति नागेशोपाध्यायस्य पंक्तयः सन्ति कृतपूर्वीकटम् इत्येतत् विषये सम्बद्धतया। एतासां पङ्क्तीनां विवरणम् इत्थं भवति। कृद्ग्रहणव्यावर्त्यं किम्? अस्मिन् सूत्रे कर्तृग्रहणो कृति इत्युक्ते कृष्णस्य कृतिः जगतः कर्ता कृष्ण इत्युक्तं। कृद्ग्रहणस्य व्यावर्त्यं कृतपूर्वीकटम् इति। अत्र कृतः पूर्वं कटः अनेन इत्यर्थे सुप्सुपा इति सूत्रेण कृत पूर्व इत्यनयोर्द्वयोः समासः क्रियते। तदनन्तरं पूर्वादिनिः इति सूत्रे अनुवर्तमाने सपूर्वाच्च इति सूत्रेण इनि प्रत्यये कृते कृतपूर्व इनि अन्त्यस्यकारस्लोपे कृतपूर्व इन् यस्येति सूत्रेण अकारस्लोपे कृतपूर्व इन् कृतपूर्विन् सुप्रत्यये शब्दाधिकार प्रक्रियायां कृतपूर्वी इति भवति। अत्र सूत्रे कृति इत्युक्त्या कृदन्तशक्तिज्ञानं यत्र क्रियायाः उपस्थितौ सः करोति तत्रैव कर्तरि कर्मणि च षष्ठी। यथा ओदनस्य पाचकः इति वर्तते। अत्र पाचकः इति कृदन्तं क्रियोपस्थितौ नाम पचुधातोपातक्रियायाः उपस्थितौ अयं नुल् प्रत्ययार्थः सः करोति। अतः तत्र कर्तरि अथवा कर्मणि च षष्ठी भवति। ओदनस्य पाचकः इत्यत्र कर्मणि षष्ठी। पाचकादीनां विक्लित्यनुकूलभूत्कारादि व्यापाराश्रये शक्तिः। अतः शक्तिग्रह सहकारेण धात्वर्थक्रियानिरूपितयोः कर्तृकर्मणोः षष्ठी भक्तिर्भवति। कृद्ग्रहण सामर्थ्यादेव अयमर्थो लभ्यते। अतीते पाठे उक्तं धातोश्च द्वये प्रत्ययाः तिङः कृतश्च तत्र तिङ्योगे नलोकावित्यादिना निषेधात् परिशेषात् कृद्योगे एव षष्ठी सिद्ध्यति हेतुः पुनः कृद्ग्रहणं किमर्थम् इति प्रश्नः कृतः। तस्य समाधानम् उक्तं। कृद्ग्रहणं व्यर्थं सत् किं ज्ञापयति इत्युक्ते यत्र क्रियायाः उपस्थितौ कृदन्तशक्तिज्ञानं सः करोति तत्रैव कर्तरि कर्मणि षष्ठी इत्येतादृशः अर्थः अस्मिन् सूत्रे कृद्ग्रहणसामर्थ्यादेव लभ्यते। एवं स्थिते कृतपूर्वी इति शब्दः न साधुः इति कस्यचन शङ्का। कथमित्युक्ते कृतम् इत्यत्र क्तप्रत्ययः यः श्रूयते जाग्रते श्रूयतां तेन क्तप्रत्ययेन यतोहि निष्ठा इति सूत्रेण अयं क्तप्रत्ययः विहितः। कृञ् धातुः सकर्मकः। तत्र सकर्मकः धातुः यः भवति तस्मात् कर्मणि क्तप्रत्ययः विधीयते। तेन कर्मणः अभिधानं तत्र वर्तते। यदा कर्मणः अभिधानम् अनभिहिते कर्मणि द्वितीय अत्र तु कृत् प्रत्ययेन कर्म अभिहितमिति हेतोः द्वितीया न प्राप्नोति। किन्तु वाक्यं कथमस्ति? कृतपूर्वी कट्टम् इति द्वितीया भक्तिः वर्तते, द्वितीया न प्रवर्तते। तदभावे यदा द्वितीया एव न प्रवर्तते तदपवादभूत षष्ठ्याः नाम प्रकृतसूत्रेण विहितायाः षष्ठ्याः प्रसक्तिरेव नास्ति। किञ्च कृतशब्दार्थस्य कटसापेक्षत्वेन असामर्थ्यात् समासः दुर्लभः। अत्र प्रसंगादुच्यते समर्थः पदविधिः इति सूत्रम्। इदं सूत्रं किं निर्दिशति इत्युक्ते यत्र द्वयोः पदार्थयोः परस्परं सामर्थ्यं वर्तते तत्रैव समासः। यथा राज्ञः पुरुषः इत्यत्र परस्परं तत्र सामर्थ्यं तत्र वर्तते इति हेतोः समासो भवति। सम्प्रति
कृतशब्दार्थस्य कटसापेक्षत्वेन झटि कुरुतः इत्युक्ते कः इति प्रश्नः वर्तते। एतावता कटसापेक्षत्वेन सापेक्षम् असमर्थवत् इति। यदा असमर्थं भवति नाम सामर्थ्यं नास्ति। सामर्थ्याभावे समर्थः पदविः इति सूत्रोक्तरीत्या समासः तत्र दुर्लभ एव। किञ्च यदा समासः नास्ति, समासे कृते सति सपूर्वाची सूत्रेण तद्धितप्रत्ययः इति प्रत्ययः कर्तव्यः। किन्तु अत्र समासः यदा नास्ति तद्धितप्रत्ययः अपि दुर्लभ एव। एतावता कृतपूर्वी कटम् इति यद्वाक्यं वर्तते, इदं वाक्यं सर्वात्मना अशुद्धमेव इति कस्यचन शङ्का। तत्र समाधानमुच्यते। अत्र भोः कृतपूर्वीकटमित्यत्र यः क्तप्रत्ययः श्रूयते अयं क्तप्रत्ययः न कर्मणि किन्तु भावे। कथं भोः क्रुयिधातुः सकर्मकः भवति, सकर्मकात् धातोः कर्मणि किल क्तप्रत्ययः कर्तव्यः, भावे कथं कर्मण्येव स्यात् इति चेत् भवदुक्तं सत्यं भोः। समाधान उच्यते। फलांशे आहार्य अभाव आरोपेण, नाम फलम् अत्र न विवक्षितं, तेन किं जातं, फलांशे आहार्य अभाव फलाभावः अत्र आरोपितः फलाभावः। फलमस्ति चेत् सकर्मकः, फलाभावे अकर्मकत्वात् भावे क्तप्रत्ययः प्रवर्तते इत्येकं समाधानम्। अथवा कटादेः कर्मणः अविवक्षया अकर्मकत्वात् भावे क्तः, नाम कर्मणः विवक्षा अत्र न क्रियते। यदा विवक्षा न क्रियते तदा अकर्मको भवति, तेन भावे क्तप्रत्ययः। किं भोः भवतां यथा इच्छा तथा भवति वा? कदाचित् कर्मणः विवक्षा भवति, कदाचित् कर्मणः अविवक्षा। सकर्मकः इत्युक्ते कर्मणा सहितः सकर्मकः, किन्तु भवता उच्यते कर्मणः अविवक्षा। कथमिदम् इति चेत् भोः नेदं मदुक्तं, प्राचीनैः इदमुक्तं यथा धातोरर्थान्तरे वृत्तेः धात्वर्थेनोपसंग्रहात् प्रसिद्धेः अविवक्षातः कर्मणो अकर्मिका क्रिया इति सकर्मकोऽपि धातुः अकर्मकः भवति इत्यत्र चत्वारि निमित्तानि उक्तानि। कथं? धातोः अर्थान्तरे वृत्तेः, अथवा धात्वर्थेन उपसंग्रहात्, अथवा प्रसिद्धेः, अथवा कर्मणः अविवक्षातः सकर्मकोऽपि धातुः अकर्मको भवति। अतः अत्र क्रुयि धातुः वस्तुतः सकर्मकः, अथापि तत्र विद्यमानस्य कर्मणः अविवक्षायाम् अकर्मकत्वमाश्रित्य भावे क्तप्रत्ययः भवति। अतः यदा भावे क्तप्रत्ययः भवति सापेक्षत्वमिति नास्ति, सापेक्षत्वाभावे समासो भवति। सति समासे तद्धितप्रत्ययः इति सिद्ध्यत्येव। एवं स्थिते एतादृशी प्रक्रिया सर्वत्र कर्तुं न शक्यते, किन्तु कृतपूर्वी कटम् अधीति इत्यादिषु एव भाष्यकारप्रयुक्तेष्वेव प्रामाणिकेषु प्रयोगेष्वेव इयं प्रक्रिया, नाम वस्तु नाम धातुः सकर्मको भवति, अथापि तत्र विद्यमानस्य कर्मणः विवक्षा इत्यादिकं सन्दर्भानुसारेण सर्वत्र न भवति, क्वचिदेव। अत्र भाष्यमपि प्रमाणं भवति। कथम् इत्युक्ते तदुक्तं भाष्ये यदा वाक्यं न तदा प्रत्ययः, यदा प्रत्ययः सामान्येन तदा वृत्तिः इति कर्तृकर्मसूत्रे भाष्यं। न तदा प्रत्ययः इत्युक्ते न तदा भावे प्रत्ययः। कदा इत्युक्ते पूर्वमुक्तं यदा वाक्यं नाम कुर्तः पूर्वं कटः अनेन इत्यत्र न तदा प्रत्ययः न तदा भावे प्रत्ययः सकर्मकत्वात्। यदा प्रत्ययः नाम भावे इति शेषः। भाष्ये यदा वाक्यं न तदा प्रत्ययः, यदा प्रत्ययः नाम कस्मिन् अर्थे भावे इति शेषः, तदा वृत्तिरेव। सा च न कदापि कर्मक्तान्तेन इत्याह सामान्येन
यदा प्रत्ययः सामान्येन इत्यत्र उक्तम् उक्तरीत्या कर्महीनार्थकक्तान्तेन इत्यर्थः अनेन तादृशक्तान्तस्य वाक्ये न प्रयोगः इति स्पष्टमेव उक्तम् अतः कृतः पूर्वं कटो अनेन इत्यत्र कर्मक्तान्त एव कृतपूर्वीकटमित्यत्र तु भावक्तान्त एव इति अस्मात् भाष्यात् लभ्यते अत्र भाष्यकारणमाशयः कृतपूर्वी इत्यत्र सापेक्षत्वेन असामर्थ्यात् कथम् इनिः इति प्रश्नस्य उत्तरमिदम् यदा इत्युक्ते यस्मिन् काले वाक्यं कृतः पूर्वं कटः अनेन इति वाक्यं तदा तस्मिन् काले न प्रत्ययः भावे क्तप्रत्ययो न तदा तस्मिन् काले सामान्येन इत्युक्ते भावक्तान्तेन वृत्तिः नाम अत्र वृत्तिशब्देन द्वयोः वृत्त्योः ग्रहणं समासः तद्धितश्च समास इत्युक्ते पूर्वं सुप्सुप इति कुर्ता पूर्वतनयोः समास इत्युक्तं तद्धितः इनि प्रत्ययः अतः यदा भावक्तान्तो भवति तदानीं तत्र समासोऽपि सङ्गच्छते तद्धितप्रत्ययोऽपि सिद्ध्यति इति अत्र नागेशाशयः एवञ्च वाक्यावस्थायां धातोः सकर्मकत्वेन कर्मण्येव क्तः कृतः पूर्वं कटः अनेन इति वाक्यावस्थायां तु कुरि धातुः सकर्मकः भवति यदा सकर्मकः तदानीं कर्मण्येव क्तप्रत्ययो भवति निष्ठा इति सूत्रेण वृत्तौ नाम कृतपूर्वी इत्यत्र तु धातोः अकर्मकत्वेन नाम अकर्मकत्वं कथम् इत्युक्ते द्वेधा उक्तं पूर्वमुक्तम् आहार्यारोपः इति नाम इदमेकं समानं द्वितीयं किम् इत्युक्ते विद्यमानस्य कर्मणः विवक्षा अकर्मकत्वात् तदानीं तु भावे क्तः सा च वृत्तिः सामान्येन इत्युक्ते कर्मरहितधातुप्रकृतिकक्तान्तेन तादृशभावक्तान्तस्य वाक्ये न प्रयोगः किन्तु वृत्तावेव अतः तत्र प्राप्ता या षष्ठी नाम कृतपूर्वी कटम् इत्यत्र प्राप्ता या षष्ठी विभक्तिः तद्वारणाय अस्मिन् सूत्रे कृति इति विशेषणम् आवश्यकमेव पाठस्य सारः एवमस्ति कर्तृकर्मणोः कृति इत्यादीनि सूत्राणि लाक्षणिकानुशासनानि भवन्ति इति नैयायिकानां मीमांसकानां च मतम् तेषां च मतं श्रीमता नागेशोपाध्यायेन विस्तरेण तत्र निराकृतं वर्तते अयमेकः अंशः अनन्तरम् अस्मिन् सूत्रे कृति इति पदं षट्सप्तम्यन्तमेव यस्य च भावेन भावलक्षणसूत्रानुसारेण षट्सप्तम्यन्तमेव भवति न तु अधिकरणसप्तम्यन्तम् इति एवम् ओदरं पचति इत्यत्र तिङन्तस्थले वा अथवा शत्राद्यन्तस्थले वा किम् इत्येव आकाङ्क्षा भवति ओदनस्य पाचकः इत्यत्र तु कस्य इत्याकाङ्क्षा भवति प्रकृतसूत्रवशात् अतः तावता उभयोः कर्मणोः भेदः नाम तिङन्तेन उपस्थाप्यं यत् कर्म तत् कर्म अन्यत् कृदन्तस्थले यत् कर्म तच्च अन्यत् इति तु नास्ति इति तन्मतं निराकृतम् एवं कृतपूर्वे शब्दस्य कथं साधुत्वम् इति शङ्का तस्याः शङ्कायाः निराकरणं महाभाष्यदिशा कृद्ग्रहणप्रयोजनम् इत्येवमाद्याः अंशाः अस्मिन् पाठे विस्तरेण विचारिताः इति शम्।